अथ नवनवतितमोऽध्यायः। कुम्भराशेः शतभिषा नक्षत्रस्य चतुर्थचरणम्। शिव उवाच पञ्चक्रोशामि ते देवी मथुरायास्तथोत्तरे हेमन्तनामकपुरं वसन्ति बहवो जनाः। तन्मध्ये वैश्यएको हि क्रयविक्रयतत्परः स सुकर्म इति ख्यातो धनं च बहु सञ्चितं। तस्य स्त्री पार्वती नाम रूपयौवनसंयुता। वैश्यश्चैव महादेवी प्रौढीं यातः सुरेश्वरी। दारिद्र्यम् अभवद्देवी दरिद्रत्वात् सुपीडितः। शतं पञ्चऋणं नीतं ब्राह्मणस्य सुरेश्वरी। व्यापारार्थं विशालाक्षी न दत्तं ब्राह्मणाय वै। सर्वं भुक्तं महादेवी बहुकाले गते सति। वैश्यस्य चाभवन् मृत्युः स भार्यस्य वरानने। मथुरायां विशालाक्षी लब्धं स्वर्गं वरं शुभं। 10,00,000मितं स्वर्ग फलं भुक्तं वरानने। भुक्तं सह कलत्रेण ततः पुण्यक्षये सति। मानुषत्वं पुनर्लेभे देशे शुभ्रू मनोहरे। धनधान्यसमायुक्तो जायते वै सुरेश्वरी। पूर्वजन्मनि देवेशी ब्राह्मणस्य धनं हृतं। न दत्तं तेन वै देवी ततः पुत्रो न जायते। अत्र शान्तिं प्रवक्ष्यामि यतः पापस्य संक्षयः। गृहवित्तषडंशेन पुण्यकार्यं च कारयेत्। आकृष्णेति ततो मन्त्रं लक्षजाप्यं च कारयेत्। 10% हवनं कुर्यात् 10% तर्पणं तथा। हरिवंशं श्रवणं देवी चण्डीपाठं शिवार्चनं। विधिवत् कारयेत् भक्त्या ब्राह्मणान् भोजयेत् ततः। 10 वर्णां ततो दद्यात् शय्यादानविशेषतः। एवं कृते वरारोहे वंशो भवति नान्यथा। व्याधिनाशो भवे देवी मम वाक्यं च नान्यथा। इति 99तमोऽध्यायः।